एकादशस्कन्धः अथ द्वाविंशोऽध्यायः 22nd chapter from श्लोका 21 चत्वार्येवेति तत्रापि तेज आपोन्नमात्मनः जातानि तैरिदं जातं जन्मावयविनः खलु चत्वार्येवेति तत्रापि तेज आपोन्नमात्मनः जातानि तैरिदं जातं जन्मावयविनः खलु संख्याने सप्तदशके भूतमात्रेन्द्रियाणि च संख्याने सप्तदशके भूतमात्रेन्द्रियाणि च संख्याने सप्तदशके भूतमात्रेन्द्रियाणि च पञ्चैकमनसा आत्मा सप्तदश स्मृतः पञ्चैकमनसा आत्मा सप्तदश स्मृतः पञ्चैकमनसा आत्मा सप्तदश स्मृतः संख्याने सप्तदशके भूतमात्रेन्द्रियाणि च पञ्चैकमनसा आत्मा सप्तदश स्मृतः तद्वच्छोडश संख्याने आत्मैव मन उच्यते षोडश संख्याने आत्मैव मन उच्यते षोडश संख्याने आत्मैव मन उच्यते भूतेन्द्रियाणि पञ्चैव मन आत्मा त्रयोदश भूतेन्द्रियाणि पञ्चैव मन आत्मा त्रयोदश भूतेन्द्रियाणि पञ्चैव मन आत्मा त्रयोदश तद्वषोडश संख्याने आत्मैव मन उच्यते भूतेन्द्रियाणि पञ्चैव मन आत्मा त्रयोदश एकादशत्व आत्मासु महाभूत इन्द्रियाणि च एकादश आत्मासु महाभूतेन्द्रियाणि च एकादश आत्मासु महाभूतेन्द्रियाणि च अष्टौ प्रकृतयश्चैव पुरुषश्च न वेद्यथ अष्टौ प्रकृतयश्चैव पुरुषश्च न वेद्यथ अष्टौ प्रकृतयश्चैव पुरुषश्च न वेद्यथ एकादशात्मासु महाभूतेन्द्रियाणि च अष्टौ प्रकृतयश्चैव पुरुषश्च न वेद्यथ इति नाना प्रसंख्यानं तत्त्वानां ऋषिभिः कृतम् इति नानाप्रसंख्यानं तत्त्वानां ऋषिभिः कृतम् सर्वं न्यायं युक्तिमत्वात् विदुषां किमशोभनम् सर्वं न्यायं युक्तिमत्वात् विदुषां किमशोभनम् सर्वं न्यायं युक्तिमत्वात् विदुषां किमशोभनम् इति नानाप्रसंख्यानं तत्त्वानां ऋषिभिः कृतम् सर्वं न्यायं युक्तिमत्वात्
उद्धव उवाच उद्धव उवाच प्रकृतिः पुरुषश्चोभौ यद्यपि आत्मविलक्षणौ पुरुषशोभो यद्यपि आत्मविलक्षणो पुरुषशोभो यद्यपि आत्मविलक्षणो अन्योन्यापाश्रयात् कृष्ण दृश्यते न भिदातयोः अन्योन्यापाश्रया कृष्ण दृश्यते विदातयोः अन्योन्यापाश्रया कृष्ण दृश्यते विदातयोः उद्धव उवाच प्रकृतिपुरुषश्चोभो यद्यपि आत्मविलक्षणो अन्योन्यापाश्रया कृष्ण दृश्यते विदातयोः प्रकृतौ लक्ष्यते ह्यात्मा प्रकृतिश्च तथात्मनि प्रकृतिश्च तथात्मनि प्रकृतो लक्ष्यते ह्यात्मा प्रकृतिश्च तथात्मनि एवं मे पुण्डरीकाक्ष महान्तं संशयं हृदि एवं मे पुण्डरीकाक्ष महान्तं संशयं हृदि एवं मे पुण्डरीकाक्ष महान्तं संशयं हृदि चेतुमर्हसि सर्वज्ञ वचोभिर्नयनैपुणैः चेतुमर्हसि सर्वज्ञ वचोभिर्नयनैपुणैः चेतुमर्हसि सर्वज्ञ वचोभिर्नयनैपुणैः प्रकृतो लक्ष्यते ह्यात्मा प्रकृतिश्च तथात्मनि एवमेव पुनरीकाक्ष महान्तं संशयं हृदि चेतुमर्हसि सर्वज्ञ वचोभिर्नयनैपुणैः त्वत्तो ज्ञानं हि जीवानां प्रमोषस्तेऽत्र शक्तितः प्रमोषस्तेऽत्र शक्तितः त्वत्तो ज्ञानं हि जीवानां प्रमोषस्तेऽत्र शक्तितः त्वमेव हि आत्ममायाया गतिं वेत्थ न चापरः त्वमेव हि आत्ममायाया गतिं वेत्थ न चापरः त्वमेव हि आत्ममायाया गतिं वेत्थ न चापरः त्वत्तो ज्ञानं हि जीवानां प्रमोषस्तेऽत्र शक्तितः त्वमेव हि आत्ममायाया गतिं वेत्थ न चापरः श्रीभगवानुवाच श्रीभगवानुवाच प्रकृतिः पुरुषश्चेति विकल्पः पुरुषर्षभ प्रकृतिपुरुषश्चेति विकल्पः पुरुषर्षभ प्रकृतिपुरुषश्चेति विकल्पः पुरुषर्षभ एष वैकारिकः सर्गः गुणव्यतिकरात्मकः एष वैकारिकः सर्गः गुणव्यतिकरात्मकः एष वैकारिकः सर्गः गुणव्यतिकरात्मकः श्रीभगवानुवाच प्रकृतिपुरुषश्चेति विकल्पपुरुषर्षभ एष वैकारिकः सर्गः गुणव्यतिकरात्मकः ममाङ्गमाया गुणमय्यनेकधा माया गुणमय्यनेकधा ममाङ्गमाया गुणमय्यनेकधा
विकल्प बुद्धिश्च गुणैर्विधत्ते विधत्ते विकल्प बुद्धि श्रवणे विधत्ते वैकारिकः त्रिविधोऽध्यात्ममेकम् वैकारिकः त्रिविधोऽध्यात्ममेकम् वैकारिकः त्रिविधोऽध्यात्ममेकम् अथादिदैवम् अधिभूतमन्यत् आदिदेवम् अधिभूतमन्यत अथादिदेवम् अधिभूतमन्यत पपाङ्गमाया गुणमय्यमेकथा विकल्पबद्धे सगुणे विधत्ते वैकारिकः त्रिविधोऽध्यात्ममेकम् अथादिदैवम् अधिभूतमन्यत दृग्रूपमार्कम् वपुरत्र रन्ध्रे दृग्रूपमार्कम् वपुरत्र रन्ध्रे दृग्रूपमार्कम् वपुरत्र रन्ध्रे परस्परम् सिद्ध्यति यस्वतखे परस्परम् सिद्ध्यति यस्वतखे परस्परम् सिद्ध्यति यस्वतखे आत्मा यदेषाम् अपरो य आद्यः आत्मा यदेषामपरो य आद्यः आत्मा यदेषामपरो य आद्यः स्वयानुभूत्या किल सिद्धसिद्धिः स्वयानुभूत्याखिलसिद्धसिद्धिः स्वयानुभूत्याखिलसिद्धसिद्धिः दृग्रूपमार्गम् वपुरत्र रन्ध्रे परस्परम् सिद्ध्यति यस्वतखे आत्मा यदेषामपरो य आद्यः स्वयानुभूत्याखिलसिद्धसिद्धिः एवं त्वगादिश्रवणादिचक्षुः एवं त्वगादिश्रवणादिचक्षुः एवं त्वगादिश्रवणादिचक्षुः जिह्वादिनासादि च चित्तयुक्तम् जिह्वादिनासादिचित्तयुक्तम् जिह्वादिनासादिचित्तयुक्तम् योऽसौ गुणक्षोभकृतो विकारः प्रधानमूलान् महतः प्रसूतः प्रधानमूलान् महतः प्रसूतः एवं त्वगादिश्रवणादिचक्षुः जिह्वादिनासादिचित्तयुक्तम् योऽसौ गुणक्षोभकृतो विकारः प्रधानमूलान् महतः प्रसूतः अहं त्रिविन्मोहविकल्पहेतुः त्रिविन्मोहविकल्पहेतुः अहं त्रिविन्मोहविकल्पहेतुः वैकारिकस्तामस ऐन्द्रियश्च वैकारिकस्तामस ऐन्द्रियश्च वैकारिकस्तामस ऐन्द्रियश्च आत्मा परिज्ञानमयो विवादो आत्मा परिज्ञानमयो विवादो आत्मा परिज्ञानमयो विवादो आत्मा परिज्ञायमयो विवादः अस्तीति नास्तीति विदार्थनिष्ठः आत्मा परिज्ञानमयो विवादः अस्तीति नास्तीति विदार्थनिष्ठः आत्मा परिज्ञानमयो विवादः अस्तीति नास्तीति विदार्थनिष्ठः व्यर्थोऽपि नैवोपरमेत पुंसाम् मत्तः परावृत्तधियां स्वलोकात् यत्त्वाभिनैवोपरमेत
स्वलोकात् यद्वाग्निनैव परमेण पुंसा मत्तः परमृत्तधियां स्वलोकात् योऽसो गुणक्षो भगवतो विकारः प्रधानः अहं निवृत्ति आत्मा परिज्ञानमयो विवादः अस्ति आत्मा परिज्ञानमयो विवादः अस्तीति नास्तीति विदार्थनिष्ठः व्यर्थोऽपि नैवोपरमेत पुंसाम् मत्तः परावृत्तधियां स्वलोकात् उद्धव उवाच त्वत्तः परावृत्तधियः स्वकृतैः कर्मभिः प्रभो उच्चावचान्यथा देहान् गृह्णन्ति विसृजन्ति च ततः परावृत्तधियः स्वकृतैः कर्मभिः प्रभो तन्ममाख्याहि गोविन्द दुर्विभाव्यम् अनात्मभिः न ह्येतत् प्रायशो लोके विद्वांसः सन्ति वञ्चिताः तद्भवाख्याहि गोविन्द दुर्विभाव्यानात्मभिः तद्प्रायशो लोके विद्वांसः सन्ति वञ्चिताः। श्रीहरये नमः। श्रीहरये नमः।